नमः सर्वेभ्यः। अद्य दशगणी प्रक्रियायां द्वितीयः वर्गः। अद्य वयं सार्वधातुकलकारेषु धातुविकरणप्रत्ययस्य योजनेन अङ्गनिर्माणं कथं भवति इति पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतवर्गे वयं धातूनां विषये, तिङ् प्रत्ययानां विषये, लकाराणां विषये प्राथमिकान् अंशान् दृष्टवन्तः। प्रक्रियायाम् आदौ धातुपाठस्य यः औपदेशिकः धातुः तत्र इत्संज्ञा सूत्राणां प्रभावेण कस्य कस्य वर्णस्य इत्संज्ञा भवति इति ज्ञात्वा तेषां वर्णानां लोपः कर्तव्यः। तदेव प्रथमं सोपानं तिङन्तप्रक्रियायां। ततः परं त्रीणि कार्याणि भवितुमर्हन्ति। यदि धातोः आदौ षकारः, मूर्धन्य षकारः अस्ति तर्हि तस्य स्थाने सकारादेशः भवति। यदि णकारः धातोः आदौ अस्ति तर्हि तस्य नकारादेशः भवति। अपि च यदि धातुः इदित् भवति तस्य नुम् आगमः भवति। एतानि कार्याणि अनैमित्तिककार्याणि अथवा प्राकृतिककार्याणि इति उच्यन्ते। अग्रे को वा प्रत्ययः भवतु, को वा लकारः भवतु, एतानि कार्याणि भवन्त्येव। अतः लकारयोजनादपि पूर्वम् एतानि कार्याणि कर्तुं शक्यन्ते। अस्माकं 20 धातूनाम् इत्संज्ञा एवं प्राकृतिककार्याणि कृत्वा किं रूपं शिष्यते इति ज्ञातव्यमासीत् गृहकार्यरूपेण। यदि युष्माभिः कृतं तर्हि उत्तरं तु तत्रैव अस्ति इत्यपि ज्ञातं स्यात्। सो तत्र अष्टाध्यायी.com इति जालस्थाने तत्र नीलवर्णे यद् रूपं दीयते तदेव उत्तरं। तत्र उत्तरं पृथक् दातव्यं नास्ति, यतोहि तदर्थमेव तत् दत्तमस्ति। इत्सम्यकवर्णानां लोपानन्तरं प्राकृतिककार्याणि कृत्वा यद्रूपं दृश्यरूपं भवति तदेव अत्र नीलवर्णेन चिह्नितमस्ति। अतः द ग्रे धूसरवर्णेन यदस्ति तत्तु मूलधातौ औपदेशिकः धातुपाठः। नीलवर्णेन यद्दृश्यते तत्तु दृश्यरूपं धातोः अथवा श्रुतं रूपं। सर्वेषु धातुरूपेषु इतः एव आरम्भः क्रियते प्रक्रियायाः। उत्तरमस्ति। केऽपि वक्तुमिच्छन्ति वा? शीघ्रं we will very quickly go through this. If maybe a few people, you can each take maybe 4 of these and quickly tell which is the itsamyaka varna and then what other things are happening. Priya Bhagini. नमस्ते। भू इत्संज्ञा नास्ति। सम्यक्। नेक्स्ट एदगुम् उपदेशे अजनुनासिक इत् तस्य लोपः एध्। नेक्स्ट अधम् उपदेशे अजनुनासिक इत् तस्य लोपः अद्। नेक्स्ट उपदेशे अजनुनासिक इत् तस्य लोपः हन्। सम्यक्, धन्यवादाः। सो सर्वत्र अन्ते विद्यमानः अकारः इत्सम्यकः उपदेशे अजनुनासिक इत्। एध तस्य उच्चारणम् अकारस्य अनुनासिक्यम् अ इति, इट्स् अ नेसल् सौण्ड्। सो एध अद हन इत्यत्र नासिक्यं भवति। हा, अग्रे श्रीलक्ष्मी भगिनी। हरि ओम्, श्रूयते वा? श्रूयते। हू इत्यत्र किमपि नास्ति। निभी इत्यत्र आदिर्निटुडवः इति निकारस्य इत्संज्ञा भी इति अवशिष्यते, तस्य लोपः कृत्वा।
दिवु इत्यत्र उकारस्य इत्संज्ञा उपदेशे अजनुनासिक इत् तस्य लोपः शिवु इत्यत्र उकारस्य लोपः इत्संज्ञा धात्वादेशः इत्यनेन शकारस्य सकारादेशः सिव् इति सम्यक् सिव् सो इत्संज्ञा धात्वादेः शः सः धन्यवादाः उषा भगिनी नमस्ते भगिनी शुयि शुयि इत्यत्र यकारस्य हलन्त्यं तस्य लोपः धात्वादेशः इति शकारस्य सकारादेशः सु इति भवति सम्यक् शी शी इत्यत्रापि हलन्त्यं तस्य लोपः इत्यनेन यकारस्य लोपः भवति इत्संज्ञा तथा लोपः पुनः सकारस्य धात्वादेश शः सः इत्यनेन सकारादेशः भवति सि इति अवशिष्यते सम्यक् तुद इत्यत्र दकारोत्तर अकारस्य उपदेशे अजनुनासिक इत् इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपः तुद इति अवशिष्यते नुद नुद इत्यत्र दकारोत्तर अकारस्य उपदेशे अजनुनासिक इत् इत्यनेन इत्संज्ञा तस्य लोपः इत्यनेन लोपः नो नः इत्यनेन नकारस्य नकारादेशः भवति नुद इति भवति सम्यक् धन्यवादः गायत्री भगिनी हरि ओम जी I have a doubt here in रुभे right रकारस्य इत्संज्ञा भवति हलन्त्यम् इत्यनेन सो तस्य लोपः भवति रुभि इत्यत्र will this इदितो नुम् धातुः न आगच्छति न अत्र वस्तुतः इर इत्संज्ञा वाच्या इति वार्तिकमस्ति इर् इति समुदायस्य एव इत्संज्ञा भवति केवलस्य इकारस्य रेफस्य पृथक् न भवति विशिष्य वार्तिकमस्ति इत्यतः अतः इदित्वेन अस्य इरित् धातूनां इदित्वेन ग्रहणं न भवति यथा टु आदिर्ञीटुडवः इत्यत्र ञि तत्रापि इकारः अस्ति ञकारः इकारः किन्तु समुदायस्यैव इत्संज्ञा दीयते केवलस्य इकारस्य न अतः इदित्वेन तस्य ग्रहणं न भवति एवम् अत्रापि न भवति इर् इति समुदायस्य इर इत्संज्ञा वाच्या इति वार्तिकेन इत्संज्ञा भवति रुभे अत्र इकारत्र अनुनासिक बेसिकली उपदेशे अनुनासिक इत्यनेन न अत्रापि समानम् इर इत्संज्ञा वाच्या इत्येव उभयत्रापि अतः उभयत्रापि नुमागमः न भवति भिद् रुध् इत्येव रुभे first ir gets the itsamya due to halantyam not halantyam ira itsamya vachya iti vartikena ir not the Tamil ir ikara repha samudayasya itsamya bhavati evam vidir yes both of them get the ir ikara and repha samudaya itself gets itsamya because of the vartika so they are not idit. Okay, got it. So root iti avashishyate. Then idir atrapi ir itsamya praknoti. Then iti avashishyate. Kanu atra upadesha janunasika iti anena ukarasya anunasika ukarasya itsamya praknoti. Tan iti avashishyate. Shanu iti anena shanu iti atra अत्रापि उपदेशचरणासिक इति कारणेन उकार अनुनासिक उकारः इत्संज्ञा प्राप्नोति शन् इति अवशिष्यते देन् धात्वादेः शः सः इत्यनेन सन् इति अवशिष्यते किमिति अवशिष्यते सण् वा सन् वा कथं नोनः सोरि नोनः न भवति नोनः इति धातोः आदेः णकारस्यैव भवति मध्ये विद्यमानस्य न भवति तत्र धात्वादेशः इत्यत्र यदि पश्यामः
षकारस्य निवृत्तिः यदा भवति तदा तन्निमित्तककार्याणां यथा ष्ठा इति धातुः अस्ति धातुपाठे ठकारः ट ठ भवति किन्तु षकारस्य यदा सकारादेशः भवति ठकारस्य थकारः so the assumption is originally there was thakara because of the shakara it was converted into thakara by shtutva. So the moment the nimitta for shtutva is lost, the shtutva, that is the thakara, is also lost. So the dhatu becomes stha. Evam atrapi shanu ityatra shakaram nimittikritya nakarah agatah. अट्कुपङ्गुं व्यवायेपि इत्यनेन यदा शकारः धात्वादेशसः इत्यनेन निवर्तते तदा नकारस्य automatically it reverts to its original stage. There is no sutra. नोनः इति केवलं यत्र धातोः आदौ नकारः तत्रैव प्रवर्तते यत्र षण् इत्यत्र मध्ये नकारः अस्ति तत्र नोनः इति न भवति शकार निवृत्तौ नकारस्यापि निवृत्तिः इत्येव लेखनीयम् अत एव सन् इति भवति सम्यक् अग्रे अन्ये केपि वक्तुमिच्छन्ति देयर आर 4 मोर ममता भगिनी अत्र डुक्री द्रव्यविनिमये अत्र इकारस्य हलन्त्यम् इति लोपः डुकारस्य आदिर्निट्टुडवः इति लोपः तत्र इति संज्ञा तस्य लोपः इति लोपः तस्य लोपः इति लोपः क्री इति अवश्यते तथा प्रीङ् इकारस्य हलन्त्यम् इति इत् संज्ञा तस्य लोपः प्री इति अवश्यते चुर् इत्यत्र उपदेशे अजनुनासिक इति अन्त्य अकारस्य अनुनासिक अकारस्य इत् संज्ञा तस्य लोपः चुर् इति अवश्यते चिति स्मृत्याम् इत्यत्र उपदेशे अजनुनासिक इति इकारस्य लोपः चित् इति अवश्यते अनन्तरं इदितो नुम् धातोः इदितो नुम् धातोः इति नकारागमः नकारस्य आगमः चित् इत्यत्र अन्त्यादचः इकारात् परः नुमागमः अतः चिन्नत् चिन्नत् इति भवति सम्यक् धन्यवादाः एतत् ज्ञातम् अत्र प्रायः धातूनाम् अर्थः अपि ज्ञातः स्यात् इति मन्ये तथापि आरम्भं कुर्मः इति एकवारं पश्यामः भू सत्तायां सत्ता अस्ति इत्येव अर्थः सो एक्सिस्टेन्स् इत्यर्थे भू धातुः तत्र एकं स्मर्तव्यं धातुपाठे निर्दिष्टाः अर्थाः दिक्प्रदर्शकाः एव इत्युक्ते स एव अर्थः अन्यः कोऽपि अर्थः नास्ति इति नास्ति अन्येषु अर्थेषु अपि प्रसङ्गवशात् धातूनां प्रयोगः दृश्यते प्रधानः अर्थः धातुपाठे निर्दिश्यते तस्य ज्ञानं महते लाभाय भवति यथा यथा वयं पठामः औपदेशिकं धातुम् अर्थेन सह मनसि कुर्मः चेत् बहु उपयोगाय भवति यत्र कुत्रापि काव्याध्ययने वा अन्यशास्त्राणाम् अध्ययने वा सर्वत्र एध वृद्धौ एधते वर्धते इत्यर्थः अधभक्षणे अति खादति हन हिंसागत्योः हन्ति इत्यस्य हिंसां करोति इत्यपि अर्थः गत्यर्थः अपि कदाचित् दृश्यते सामान्यतः न दृश्यते हिंसार्थः एव प्रधानः किन्तु अस्ति गत्यर्थकत्वमपि अस्ति हु दान अदनयोः इत्यस्ति दान आदानयोः इति कदाचित् पाठः दृश्यते दानं जुहोति इत्यत्र हविः ददाति इत्यर्थः टु ऑफर इन सैक्रिफाइस इत्यर्थे जुहोति इति प्रयोगः अदनं
इति भक्षणम् इत्यर्थे अपि अस्ति। ञिभि भये भयार्थकं जानीमः। दिवधातोः बहवः अर्थाः सन्ति। क्रीडा दीव्यति, टु प्ले, टु गैम्बल स्पेसिफिकली इज दीव्यति। विजिगीषा जेतुम् इच्छा इत्यर्थे अस्ति। व्यवहारः अगेन टू mortgage something or to to bet something इत्यर्थे अस्ति। द्युति द्युतिः दीप्तिः इत्यर्थे अस्ति। स्तुतिः स्तवनं। मोदः आनन्दः। मदः स्वप्नः। कान्तिः गतिः एवं बहुषु अर्थेषु अस्ति। प्रसिद्धाः प्रयोगाः सामान्यतः क्रीडा व्यवहारः द्युतिः इत्यादिषु अर्थेषु। दीव्यन्ति इति देवः देवशब्दः अपि दिवधातोरेव निष्पन्नः। तत्र कान्तिः अथवा द्युतिः इत्यर्थः स्वीक्रियते। सिव शिवु तन्तुसन्ताने सीव्यति, सो टु वीव वस्त्राणां निर्माणे टु वीव इत्यर्थः। टु स्यू सूइंग टु सू अ ड्रेस इत्यर्थे अपि उपयुज्यते व्यवहारे। शून्य अभिशवे सुनोति, तत्र सोमयागदिषु अथवा कदाचित् अन्येषु अर्थेषु अपि तस्य सोमलतायाः पेषणं क्रियते, ततः रसनिष्पादनार्थं। So something like arekyardu. So to grind something to get the juice out of it is abhishava. Shinya bandhane sinoti badhnati ityarthaha. Tuda vyathane, so to cause pain, to prick, to insult ityadishu artheshu asti. Nuda prerane, nudati, to push, to instigate somebody. To push, literally push a cart is also nudati. Rudhir avarane, so to close something, to keep it covered or to prevent it from movement. So runadhi. Bhidir vidarane, bheda, to break into two is bhidir dhatu. Tanu vistare, tanoti, vitanoti, vistarayati, to spread. Shanu dane, dadati ityarthaha. Dukrinya dravya vinimaye, krinati, to exchange dravyas. Okay, though we say to buy, in those days initially to buy something you had to give something, like barter was more common than paying in money, but to buy ityarthaha idanim prasiddhaha. Prinati, tarpane, tarpayati, to satisfy somebody, to please somebody. Athava kantihi, to shine ityarthe. Churasteye, jnayate. Steya shabdasyaiva arthaha na jnayeta. Chorayati iti tu sarve janantyeva. Chiti smrityam, chintayati, to remember, to think. Think means you are trying to recollect something which is already in the memory. If it is not in the memory, you cannot think and get it. Okay. So smrityam ityarthaha. Evam dhatunam arthaha jnataha. Agre gacchamaha. Adau sarvadhatuka lakareshu tinganta prakriya katham bhavati iti janimaha. अत्र एकं वक्तव्यं भवति, केन क्रमेण तिङन्तप्रक्रियायाः अध्ययनं क्रियते। मुख्यः विषयः, अतः आरम्भे किञ्चित् वदामि, बहु विस्तरेण न। तत्र सिद्धान्तकौमुदीं पश्यामः चेत् किं करोति, एकैकं धातुं स्वीकृत्य तस्य 10 लकाराः, 10सु लकारेषु रूपसिद्धिः तत्र दीयते। तत्रापि केन क्रमेण, अकारादिक्रमेण, लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इत्येवं क्रमेण 10सु लकारेषु, लेट् लकारः नास्ति, आशीर्लिङ् विधिलिङ् आशीर्लिङ्, तेन क्रमेण एकैकस्य एकं भूधातुं स्वीकृत्य तस्य 10सु लकारेषु रूपसिद्धिः, अनन्तरं द्वितीयः धातुः, अनन्तरं तृतीयः धातुः इत्येषः सिद्धान्तकौमुद्याः क्रमः। सिद्धान्तकौमुद्याः रचनाक्रमः यदा चिन्त्यते तदा सम्यक् अस्ति, यतोहि धातुं स्वीकृत्य तस्य रूपनिर्माणम् इति भवति।
किन्तु यदा वयम् अध्ययनं कुर्मः तत्र कश्चित् क्लेशः अनुभूयते। किमर्थम् इति चेत् लट्लकारस्य या प्रक्रिया अस्ति, लिट्लकारस्य या प्रक्रिया अस्ति सर्वथा भिद्यते। लट्लकारः सार्वधातुकलकारः, लिट्लकारः आर्धधातुकलकारः। विशिष्य लिट्लकारे द्वित्वादि विशिष्टानि कार्याणि भवन्ति। तदनन्तरं लुट्लकारं प्रति गच्छामः चेत् तत्र पुनः भेदः इत्यतः ज्ञाने कश्चित् क्लेशः अनुभूयते। लट्लकारानन्तरं लोट्लकारं प्रति आगच्छामः, झटिति आगच्छामः चेत् प्रक्रिया बहु सरला। यतोहि the lot prakriya is based on lat. You are just changing a few things to get to lot. So if you do lat and immediately lot, it is very easy. Whereas lang lit lut lit sarvam samapya lot lakaram prati agachamah chet vismrutam bhavati lat lakare kim kritam iti. अतः कश्चन क्लेशः अनुभूयते सिद्धान्तकौमुदी क्रमे। अन्येषु क्रमेषु किं कुर्वन्ति, तत्र समानरीत्या ये लकाराः भवन्ति तेषां युगपत् अध्ययनं कुर्वन्ति। विशिष्य अष्टाध्यायी क्रमे तत्र ज्ञाने सौकर्यं भवति. It is easier to understand because there are common features among lakaras. विशिष्य सार्वधातुक लकारे आर्धधातुकेषु अपि दृश्यते. So ekasya lakarasya bhinna dhatunam rupani. Say if I say bhavati, that is how we learn initially. I don't learn 10 lakaras of bhavati and then learn pathati. I say bhavati bhavatah bhavanti, similarly pathati patatah pathanti, similarly nrityati nrityatah nrityanti. Tatra sarvatra there is a pattern. That pattern is because the underlying prakriya is similar. So it is usually easier to understand or to study the Tinganta Prakriya lakara wise rather than dhatu wise. Ubhayathapi shakyate ashakyamiti na astutah maya dhatu kramena iva adhitam kaumudyaha kramena iva adhitam kintu tatrapi yada evam लघुना समयेन अध्येतुम् इच्छामः अथवा सर्वेषां धातूनां सर्वलकार रूपाणि ज्ञातुम् इच्छामः तत्र लकारक्रमेण अध्ययनं सुलभतरम् इति तेन क्रमेण एव मया इदानीं पाठ्यते. It is something like a factory. Say if there is a factory where the car is to be manufactured. One way is to say I will start with one car, I will manufacture its tires, then its steering, then its body, then everything, I'll assemble it and then go to the next car. Or there is way that it is all divisions. Okay, I'll manufacture say 20, if I want 20 cars, I'll manufacture 20 steerings together because it's easier. I mean, you can do it quicker. It's all the same. There may be some change in some design, but general concept of steering wheel is the same. The general concept of the wheels is the same. And finally, you put them together. Okay. We know that for mass manufacture, that approach works better. Ataha tenaiva kramena adhuna adhyayanam kurmaha. Punaha kintu avadhanam datavyam anena kramena yada kriyate, tada the assembly is also equally important. You have to know in which order to assemble. You will first learn in bits and pieces, but along with that we should also learn how to put them together. Yaneva yati eva pithika alamiti bhati. Idanim ataha ado king kurmaha sarvadhatuka lakaraha lat lot lang vidhiling ityete lakaraha sarvadhatuka lakaraha adau eteshu lakareshu सर्वेषाम् इत्युक्ते विंशतेः धातूनां रूपाणि रूपनिर्माणं कथम् इति ज्ञात्वा अनन्तरम् अर्धधातुकलकारान् प्रति गच्छामः. तत्रापि आदौ लट् अनन्तरं लोट् इत्येवं लकारक्रमेण अध्ययनं कुर्मः इति प्रथमम्. सार्वधातुकलकारेषु पश्यामः सामान्यतः किं भवति इति चेत् आदौ धातुः अस्ति. धातोः लकारस्य योजनं क्रियते. सर्वेषु लकारेषु इयमेव धातुः भवति, धातोः तस्मिन् अर्थे लकारः योज्यते. यदि सार्वधातुकलकारः तर्हि अनन्तरं लकारस्य स्थाने तिङ् प्रत्ययः भवति. तदपि दृष्टं लस्य इति अधिकारः लकारस्य स्थाने पुरुषं वचनम् आश्रित्य तिङ् प्रत्ययः भवति. तदनन्तरं सार्वधातुकलकारेषु मध्ये
गणविकरणः भवति। भिन्नेषु गणेषु भिन्नः विकरणप्रत्ययः भवति। तदनन्तरं किं भवति इति चेत् धातु गणविकरणः, एतयोः योजनेन एकम् अङ्गं सिद्ध्यति। So combining dhatu and ganavikarana, we get the anga for the ting pratyaya. यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इति सूत्रं, यस्मात् धातोः तिङ् प्रत्ययः विधीयते तदादि शब्दस्वरूपं. So starting from the dhatu and including the vikarana will be the anga for the ting pratyaya. अतः धातु गणविकरणयोः योजने किमपि विशिष्टं कार्यमस्ति चेत् तत् कुर्मः, तदा किं सिद्ध्यति, तिङ् प्रत्ययस्य अङ्गं सिद्ध्यति। अनन्तरं किं भवति, तिङ् प्रत्ययस्य परिवर्तनं भवति। अस्माभिः दृष्टं तिङ् इति 18 प्रत्ययाः, तिप्तस्झ सिप्तस्थमिब्वस्मस् तातां झ थासाथां ध्वम् इड्वहि महिङ्। सर्वेषु लकारेषु एते एव प्रत्ययाः, किन्तु लट्लकारे भिन्नं श्रूयते, लङ्लकारे भिन्नं श्रूयते। किमर्थम् इति चेत् लकाराधारेण अङ्गाधारेण च प्रत्ययस्य परिवर्तनं भवति। अतः प्रत्ययस्य परिवर्तनं कथं भवति इति ज्ञातव्यम्। इदानीम् अङ्गं सिद्धं, प्रत्ययः, प्रत्ययस्य परिवर्तितं रूपं सिद्धं। तदनन्तरं किं कुर्मः, अङ्गस्य प्रत्ययस्य च योजनेन अन्तिमं रूपं सिद्ध्यति, तिङन्तरूपं सिद्ध्यति। So 3 main sections. First section is to form the anga by joining the dhatu with the vikarana. Second main section is to understand how the pratyaya is modified based on the lakara, based on the anga. Then we join the anga and the pratyaya and arrive at the final tinganta. Tatra madhye इतोपि सोपानानि भवन्ति, किन्तु मुख्यतः एवं 3 भागाः भवन्ति। धातोः विकरणस्य योजनं, प्रत्ययस्य परिवर्तनम्, अङ्गस्य तिङ् प्रत्ययस्य च योजनम् इति। अद्य वयम् एतम् अंशं पश्यामः, धातोः विकरणस्य च योजनम्। यथा उक्तं 4 सार्वधातुकलकाराः, तत्र धातुः अस्ति, गणविकरणः अस्ति, तिङ् प्रत्ययः अस्ति। धातु गणविकरणयोः योजनेन अङ्गं सिद्ध्यति। के गणविकरणाः एतदपि द्वितीयाध्याये दृष्टमस्ति। एकवारं पुनरावर्तनं कुर्मः। प्रथमः गणः भ्वादिः, तत्र शप् इति विकरणः, कर्तरि शप् इति सूत्रम्। कर्तृर्थे सार्वधातुके परे धातोः शप् स्यात्। शप् इति औत्सर्गिकः विकरणः, कस्य गणस्य इति नास्ति। यत्र अन्यः विशिष्टः विकरणः नास्ति तत्र शबेव भवति। शप् इत्यत्र शकारस्य पकारस्य इत्संज्ञायाम् अ इति भवति। सो पठ् अ ति अ इति विकरणः। द्वितीयः अदादिगणः, तत्रापि शप् प्रत्ययः भवति, तस्य लुक्, लुक् इत्युक्ते लोपः, प्रत्ययस्य लुक् श्लु लुपः, प्रत्ययस्य लोपः भवति। अधिप्रभृतिभ्यः शपः इति सूत्रम्। अतः मध्ये विकरणः न श्रूयते। जुहोत्यादिगणे अपि शप् विकरणः, तस्य श्लु शब्देन लोपः क्रियते। जुहोत्यादिभ्यः श्लुः। अत्रापि विकरणस्य विकरणप्रत्ययः न श्रूयते, किन्तु लुकः श्लोः च श्लुनः च भेदः अस्ति। कः भेदः इति अद्य पश्यामः। दिवादिगणे श्यन् य इति भवति, नृत्यति। स्वादिगणे स्वादिभ्यः श्नुः सु नु ते नु इति विकरणः। तुदादिगणे श प्रत्ययः। सो श इत्यत्रापि अ इति शिष्यते, शप् इत्यत्रापि अ इति शिष्यते, किन्तु पुनः तत्र भेदः अस्ति। सो लिख् अ ति लिखति इत्यत्र श विकरणः। रुधादिभ्यः श्नम् न इति विकरणः। तनादिभ्यः उ विकरणः, तन् उ ते। क्रियादिभ्यः श्ना
पुनाति चुरादिभ्यः शप् भवति पुनः अन्यदपि भवति एवं अस्य कथं अत्र यानि उदाहरणानि दर्शितानि तत्र धातोः विकरणस्य च योजने क्लेशः एव नास्ति पठ अपठ नृत्य नृत्य सुनु सुनु तादृशानि एव उदाहरणानि मया चितानि किन्तु कदाचित् तत्र भेदः भवति तत् कथं भवति इति अद्य जानीमः एतावत् पर्यन्तं केऽपि प्रश्नाः सन्ति चेत् हस्तम् उन्नयन्तु कश्चित् एकः प्रश्नः अस्ति अस्तु अग्रे गच्छामः एकं क्षणं जस्ट गिव मी वन मोमेंट अङ्गनिर्माणम् इदानीम् अधीयते तत्र धातुः विकरणप्रत्ययः प्रथमः भ्वादिगणः भ्वादिगणस्य विकरणप्रत्ययः अस्ति कर्तरि शप् यथा उक्तम् औत्सर्गिकः विकरणः कस्य गणस्य इति नास्ति भ्वादिभ्यः शप् इति न कर्तरि शप् इत्येव सूत्रं सार्वधातुके इति अनुवर्तते कर्त्रर्थे सार्वधातुके अतः लकाराः कर्तरि कर्मणि भावे भवन्ति कर्त्रर्थे एव गणविकरणाः भवन्ति कर्मणि भावे च सर्वेभ्यः धातुभ्यः यक् इति सामान्यः विकरणः भवति कर्त्रर्थे एव भिन्नेभ्यः गणेभ्यः भिन्नाः विकरणप्रत्ययाः भवन्ति एते सर्वे अधिकाराः सन्ति प्रत्ययः परः अद्युदात्तः धातोः इति कौमुद्याः अर्थः अस्ति कर्त्रर्थे सार्वधातुके परे धातोः शप् स्यात् सो सार्वधातुके परे आदौ तिङ् प्रत्ययः अनन्तरमेव विकरणप्रत्ययः भवति यद्यपि वयम् इदानीम् आदौ धातु विकरणं योजयामः तत्र तिङ् प्रत्ययः अस्ति चेदेव विकरणः भवति अतः धातोः लकारः लकारस्य तिङ् प्रत्ययः अनन्तरमेव मध्ये विकरणः the order is not dhatu plus vikarana and then ting it is dhatu plus ting and then the vikarana okay so kartrarthe sarvadhatuke pare dhatoh shap syat shapau itau shap iti pratyayah tatra षकारस्य लशक्वतद्धिते इति संज्ञा भवति पकारस्य हलन्त्यम् इति अ इति अवशिष्यते इदानीम् अयं पित् प्रत्ययः सार्वधातुकलकारेषु पित् अपित् एतयोः महान् भेदः अस्ति पित् प्रत्ययः अस्ति चेत् सम्भवे सति गुणः भवति सम्भवे सत्येव सर्वत्र गुणः भवति इति न यदि अंगम इगन्तम् अस्ति अथवा लघुपदम् अस्ति सार्वधातुक अर्धधातुकयोः पुगन्तलघुपदस्य च इति सूत्रद्वयेन गुणः विधीयते यदि सम्भवः अस्ति तर्हि सः गुणः भवति इत्यर्थः शप् प्रत्ययः यत्र भवति पित् प्रत्ययः उदाहरणम् इदानीमेव पश्यामः भूधातुः अ इति विकरणः तत्र सार्वधातुक अर्धधातुकयोः इति सूत्रम् बहु प्रसिद्धं बहु सामान्यं सूत्रं तिङन्त प्रकरणे सार्वधातुके अर्धधातुके च परे प्रत्ययः द्विविधः एव सार्वधातुकः अथवा अर्धधातुकः उभयोः प्रत्यययोः परयोः गुणः इति अनुवर्तते मिदेर्गुणः इत्यतः अङ्गस्य गुणः भवति सार्वधातुक प्रत्यये अथवा अर्धधातुक प्रत्यये परे अङ्गस्य गुणः भवति कीदृशस्य अङ्गस्य परिभाषा अस्ति इको गुणवृद्धि यत्र यत्र गुणः भवति वृद्धिः भवति इत्युच्यते तत्र इकः इति षष्ठ्यन्तस्य पदस्य अध्याहारः क्रियते इकः अङ्गस्य येन विधिस्तदन्तस्य इत्यनेन इगन्तस्य अङ्गस्य गुणः तदेव सूत्रार्थे अनयोः परयोः इगन्ताङ्गस्य गुणः स्यात् अङ्गम् इगन्तम् इ उ ऋ ल एतदन्तम् अस्ति चेत् गुणः भवति सो सार्वधातुक अर्धधातुकयोः इत्यनेन गुणे ऊकारस्य ओकारः
इकारस्य एकारः, उकारस्य ओकारः, ऋकारस्य अर्, एतदेव गुणः इत्युक्ते तावदेव। सो अत्र उकारस्य ओकारः स्थानसाम्यम्, ओष्ठं कण्ठोष्ठम् इति स्थानसाम्यात् ओकारः। भो अ एचो अयवायावः सन्धिसूत्रं सर्वैः ज्ञायते इति मन्ये। सो ओकारस्य अकारे परे अवादेशः भवति, भव इति अङ्गम्। सो भू अ भो अ भव, सार्वधातुकार्धधातुकयोः एचोयवायावः इति सूत्रद्वयम्। भव इति अङ्गम्। सो सार्वधातुक लकारेषु रूपाणि पश्यामः चेत् भवति, भवतः, अभवत्, अभवताम्, भवतु, भवतां, सर्वत्र भव इति खण्डः श्रूयते। किमर्थम्? एतदेव अङ्गम्। सर्वेषु सार्वधातुकलकारेषु शप् भवति, शपि परे धातोः गुणः अवादेशः। सो भू अ भो अ भव। एध एध अ, अत्र गुणस्य प्रसङ्गः नास्ति। किमर्थम्? इगन्तं नास्ति। गुणविधायकम् अन्यत् सूत्रमस्ति पुगन्त लघुपध। उपधायां लघुवर्णः अस्ति चेत् गुणः भवितुमर्हति। अत्र तु एकारः, सः लघुवर्णः न, अतः गुणः न भवति। एध अ एध इत्येव अङ्गम्। भव एध। स्पष्टम्? कुत्रापि मध्ये प्रश्नाः सन्ति चेत् कृपया हस्तमुन्नयन्तु अथवा अन्ते पृच्छन्तु, अहम् अग्रे गच्छामि। द्वितीयः गणः अस्ति अदादिगणः। अदादिगणे अपि कर्तरि शप् इत्यनेन शबेव भवति। तस्य शपः विशिष्टं सूत्रमस्ति, अधिप्रभृतिभ्यः शपः लुक् इति अनुवर्तते। सरलम्। अधिप्रभृतिभ्यः परस्य शप् प्रत्ययस्य लुक् भवति। सो अदादिगणस्य ये धातवः तेभ्यः धातुभ्यः शप् इति प्रत्ययः क्रियते, तस्य लुक् भवति। लुक् इत्युक्ते लोपः इत्येव अर्थः। अदर्शनं लोपः। सो अद् अ प्रत्ययस्य लोपे अद् इति अङ्गम्। अत्ति, अद्तः, अत्तः, अद् अन्ति, अदन्ति। एवं हन् अ प्रत्ययस्य लोपे हन् इति अङ्गम्। द्वितीयगणे लोपः एव, अग्रे किमपि नास्ति। तृतीयगणे तु विशेषः अस्ति, जुहोत्यादिगणः। तत्रापि प्रत्ययस्य लोपः भवति, किन्तु लुक् न। तत्र श्लु इत्यनेन लोपः क्रियते। जुहोत्यादिभ्यः श्लुः। अनुवृत्तिः अधिकारः किमपि नास्ति, बहु सरलं। शपः इति तु अस्ति। अधिप्रभृतिभ्यः शपः इत्यतः शपः इति अनुवृत्तिः भवेत्, अहं सूचयामि। सो देयर इज अनुवृत्ति ऑफ शपः। सो जुहोत्यादिभ्यः विहितस्य शपः श्लुः भवति, शपः लोपः भवति इत्यर्थः। तर्हि कः भेदः? द्वितीयगणे अपि लोपः, अत्रापि लोपः इति चेत् श्लु शब्देन यत्र लोपः क्रियते तत्र विशिष्टं कार्यमस्ति श्लौ इति सूत्रम्। धातोः द्वे स्तः, धातोः द्वित्वं भवति। सो श्लौ इति सूत्रं द्वित्वप्रकरणे अस्ति। सो 6.1.10 if we go and look at the अष्टाध्यायीं पश्यामः चेत् अध्यायस्य आरम्भः एव एकाचो द्वे प्रथमस्य अजादेः द्वितीयस्य द्वित्वं भवति। सो प्रथमस्य एकाचः द्वित्वं भवति। द फर्स्ट सिलेबल, एकाच् इत्युक्ते एकः अच् यस्य, द फर्स्ट वोवेल and any consonants which occur before the vowel and after the vowel. अग्रिम अच् पर्यन्तं यावदस्ति तत् सर्वमपि एकाच् इत्युच्यते, तस्य द्वित्वं भवति। यदि अजादिः अनेकाच् धातुः अस्ति तत्र तु द्वितीयस्य एकाचः द्वित्वम् इति। इदं सूत्रं
सामान्यतः प्रत्ययान्तधातुषु एव उपयुज्यते। औपदेशिकधातुषु एकाचो द्वे प्रथमस्य इत्यनेनैव द्वित्वं क्रियते। सो श्लौ अत्रैव लिटि लिट्लकारे धातोः द्वित्वं भवति, अग्रे पश्यामः। एवमेव श्लौ सन्यङोः सन्नन्ते धातोः द्वित्वं भवति, पठ पिपठिष गम जिगमिष। सो लिट्लकारे भवति पपाठ जगाम। एवमेव श्लौ श्लु श्लुना यत्र लोपः क्रियते शपः तत्र धातोः द्वित्वं भवति इति विशेषः। सो श्लौ इत्यनेन धातोः द्वे स्तः। द्वे इत्युक्ते किम्? The consonant and the vowel together we will duplicate. So hu dhatuhu prathamah, hu a shap shapah juhotyadibhya shluhu ityanena shlu shlau द्वित्वं भवति। सो हु इत्यस्य हु हु इति भवति। एवं भी शप शपः श्लुः द्वित्वे कृते भी भी इति भवति। अत्र द्वित्वे कृते संज्ञा द्वयं भवति, बहु मुख्यं। पूर्वोऽभ्यासः उभे अभ्यस्तम्। द्वित्वे कृते पूर्वः, the first part of the repeated one, is called abhyasah. Abhyasah iti व्याकरणस्य संज्ञा। कः अभ्यासः? द्वित्वे कृते पूर्वं हु इति अभ्यासः, भी भी इति द्वित्वे कृते प्रथमः भी इति अभ्यासः। सो पूर्वः अभ्यासः, उभे अभ्यस्तम्। The two together is called abhyastam. So द्वित्वे कृते प्रथमस्य भागस्य अभ्यासः इति संज्ञा दीयते, समग्रस्य अभ्यस्तम् इति संज्ञा दीयते। अभ्यस्तसंज्ञायाः उपयोगः अग्रे क्रियते। So we will use the अभ्यस्तसंज्ञा in the next class. अद्य तु अभ्यासः अभ्यास कार्याणि इति भवन्ति। तत्र everywhere we don't hear it similar, right? So if the dhatu is da, we don't say dadati, we say dadati. If the dhatu is patha, it doesn't become patha patha, it becomes pa patha. Evam prathamasya dvitve krite prathamaha yah bhagaha abhyasah तत्र परिवर्तनानि भवन्ति। There are specific karyas which are called abhyasa karyani. So द्वित्वे कृते अभ्यास कार्याणि कर्तव्यानि भवन्ति। कानि अभ्यास कार्याणि? वस्तुतः बहूनि सन्ति, किन्तु सामान्यतः चत्वारि अभ्यास कार्याणि उपयुज्यन्ते। So there are 4. This is used both in थर्ड गण, तृतीय गण। एवमेव लिट्लकारे अभ्यासकार्यं समानं। लिट्लकारे द्वित्वं कुर्मः चेत् सन्नन्ते द्वित्वं कुर्मः, श्लौ द्वित्वं कुर्मः, सर्वत्रापि अभ्याससंज्ञा समानरीत्या भवति, अभ्यासकार्याणि अपि समानानि भवन्ति। प्रथमम् अभ्यासकार्यम् अस्ति हलादिः शेषः। कः अर्थः? अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलः लुप्यन्ते। So the first consonant remains, other consonant of the abhyasa. एतत् स्मर्तव्यम्। अभ्यासस्य विषये एव द्वितीयः खण्डः यः अस्ति सः तथैव भवति, तत्र किमपि परिवर्तनं न भवति। अभ्यासे एव प्रथमस्य व्यञ्जनस्य शेषः अन्येषां व्यञ्जनानां लोपः भवति। यथा वन्द् धातुः अस्ति, यदा द्वित्वं कुर्मः, वन्द् धातुः प्रथमगणे, अतः लट्लकारे श्लू प्रत्ययः न भवति, द्वित्वं न भवति, लिट्लकारे भवति। तत्र यदा द्वित्वम् अस्ति, वन्द् वन्द्,
तत्र वकारः नकारः दकारः अभ्यासे त्रयः हलः सन्ति प्रथमः शिष्यते अन्ये हलः लुप्यन्ते अन्येषां व्यञ्जनानामेव लोपः स्वरः तथैव भवति अतः वन्द् वन्द् ववन्द् हस् हस् ह हस् सकारस्य लोपः सो प्रथमं कार्यम् एतदेव आदिः हल् शिष्यते अन्येषां व्यञ्जनानां लोपः क्रियते पठ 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 लिख लिख लि लिख खाद् खाद् खा खाद् प्रथमं व्यञ्जनं शेषयित्वा अन्येषां व्यञ्जनानां लोपः क्रियते द्वितीयं कार्यमस्ति ह्रस्वः अभ्यासे यः स्वरः अच् वर्णः अस्ति तस्य ह्रस्वः भवति सो दा दा ददा भी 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 यः कोऽपि स्वरः खा खाद् ख खाद् अभ्यासस्वरस्य ह्रस्वः भवति तृतीयम् अभ्यासकार्यमस्ति कुहोश्चुः कुहोः कु इत्युक्ते कवर्गः क ख ग घ ङ कवर्गः हु इत्यत्र हकारः हकारः एव विवक्षितः कवर्ग हकारयोः चवर्ग आदेशः भवति सो ककारस्य चकारः कु कुप् धातुः अस्ति कुप् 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 तत्र हलादिशेषः इत्यनेन लोपे कृते कु कुप् इति भवति तत्र आदौ विद्यमानस्य ककारस्य चकारः भवति चुकुप् सो सर्वत्र यत्र धातुः कवर्गादिः अस्ति तत्र चवर्गः श्रूयते खाद् इत्यस्ति चेत् चखाद गम इत्यस्ति चेत् जगम गकारस्य जकारः ककारस्य चकारः हकारस्य हस् तत्र हकारस्य झकारः एतत्तु यैः सन्धिप्रकरणम् अधीतमस्ति अत्र आन्तरतम्यं ककारस्य कवर्गस्य चवर्गः इत्युक्ते सरलं प्रथमस्य प्रथमः तृतीयस्य तृतीयः इत्येवं हकारस्य आदेशः इत्युक्ते कः भवति इति चेत् तत्र बाह्यप्रयत्नसाम्यम् आन्तरतम्यं स्थाने अन्तरतमः कथम् अन्तरतमः हकारः संवार नाद घोष महाप्राण इति बाह्यप्रयत्नाः झकारस्यापि संवार नाद घोष महाप्राण ये एतद्विषये न जानन्ति इदानीं तु हकारस्य झकारः भवति इति जानन्तु अनन्तरं ज्ञातुं शक्यते यु शुड आइडियली नो दिस हकारस्य झयोः इति हल् सन्धौ पूर्वसवर्णसन्धिः सर्वत्रापि वर्गचतुर्थः एव आदेशः भवति एवं व्यञ्जनानां लोपः प्रथमव्यञ्जनं शेषयित्वा अन्येषां व्यञ्जनानां लोपः दीर्घः अस्ति चेत् ह्रस्वः कवर्गस्य हकारस्य च चवर्गादेशः and the last one is abhyase charcha अभ्यासे झलां जश् चर्च इति सूत्रस्य अर्थः अभ्यासे झलां जश् अथवा चर् इत्युक्ते वर्गस्य चतुर्थवर्णः अस्ति चेत् तस्य जष्ट्वं तृतीयवर्णः आदेशः भवति द्वितीयवर्णः अस्ति चेत् प्रथमः आदेशः भवति बेसिकली महाप्राणस्य स्थाने अल्पप्राणः भवति आदौ महाप्राणः न भवति अत्र this is a wrong example I'm sorry gagam is an example for kuhoshchuh क्षम्यताम् so gagam इत्यत्र अभ्यासे चर्चा इति नास्ति गकारस्य जकारः अत्रापि कुहोश्चुः इत्यनेन गकारस्य जकारः कृतः यत्र तु महाप्राणः अस्ति यथा घु घुष् घुष् धातुः तत्र घुष् घुष् हलादिशेषः इत्यनेन लोपे कृते घु घुष्
अस्य घु इत्यत्र कवर्ग अक्षरं, कवर्गाक्षरम् इत्यतः चुत्वं भवति, चुत्वं भवति चेत् झु घुष् इति भवति, तस्य अग्रे जु घुष्। सो अत्र झकारस्य जकारः अभ्यासे चर्च इति सूत्रेण क्रियते। एवं फ फल प फल इति भवति। सो फकारस्य पकारः द्वितीयस्य प्रथमः, चतुर्थस्य तृतीयः, एतत् कार्यं तु अभ्यासे चर्च इति सूत्रेण क्रियते। सो प्रथमवारं यदि पठ्यते बहु अधिकम् इति भाति, किन्तु इयं प्रक्रिया सर्वत्र द्वित्वे भवति। This is useful to you not only for this. यत्र कुत्रापि सन्नन्ते लिट्लकारे सर्वत्रापि इदं सामान्यमेव। So these four are very very common, सर्वत्र उपयुज्यते। द्वित्रवारम् अभ्यासं कुर्वन्ति चेत् सरलमेव। हलादिशेषः इत्यनेन प्रथमं व्यञ्जनं शिष्यते, अन्येषां व्यञ्जनानां लोपः भवति। ह्रस्वः इत्यनेन अभ्यासस्य ह्रस्वः भवति। कुहोश्चुः कवर्ग हकारयोः चवर्गादेशः भवति। महाप्राणस्य अल्पप्राणः भवति। एतेषु यद्यच्छक्यं तत् सर्वं भवति। It is not that only one of these will apply. Whatever is possible can apply depending on the dhatu. यथा ह्री धातुः अस्ति। ह्री इति तृतीयगणे एव धातुः, जुहोत्यादिगणस्य धातुः। शप् प्रत्ययः क्रियते। जुहोत्यादिभ्यः श्लुः इत्यनेन श्लु, श्लौ इति द्वित्वं भवति। द्वित्वं भवति चेत् ह्री ह्री इति अस्ति। इदानीम् आदौ हलादिशेषः इत्यनेन हृ, अत्र व्यञ्जनद्वयम् अस्ति, तत्र प्रथमं व्यञ्जनं शिष्यते। हकारः शिष्यते, रेफः लुप्यते। सो हि ह्री। इदानीं ह्रस्वः, सो हि ह्री ईकारस्य इकारः। अनन्तरं कुहोश्चुः, हकारः अस्ति अतः झि ह्री। अन्ते अभ्यासे चर्च जिह्री, जिह्रेति, लज्जते इति अर्थः। तत्र जिह्री एकस्मिन्नेव धातौ सर्वाणि अभ्यासकार्याणि अत्र भवन्ति, डिपेंडिंग ऑन द धातु। कदाचित् यथा इदानीम् अस्माकं धातुद्वयं पश्यामः। हु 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 श्लौ इति द्वित्वे कृते हु हु, अत्र हलादिशेषः इति नापेक्ष्यते, एकः एव हल् अस्ति। ह्रस्वः अस्ति अतः तदपि नास्ति। कुहोश्चुः इत्यनेन हकारस्य झु हु, अभ्यासे चर्च इत्यनेन अल्पप्राणे जु हु इति अङ्गम्। भी शप् श्लौ, जुहोत्यादिभ्यः श्लुः, श्लौ इति द्वित्वं। भी भी, अत्र ह्रस्वः भवति। भी भी, अनन्तरं महाप्राणस्य अल्पप्राणः बि भी। एवञ्च अस्माकम् अङ्गद्वयमस्ति जु हु बि भी। प्रश्नाः सन्ति चेत् पृच्छन्तु। Are these used in nouns also? No. इदं द्वित्वं तु धातोः एव द्वित्वम्। एकाचो द्वे प्रथमस्य इदं प्रकरणमेव धातोः द्वित्वं। धातोः द्वित्वे एव अभ्याससंज्ञा भवति, अभ्यासस्य कार्याणि भवन्ति। So unless you have a noun which is derived from these dhatus, even then it is very rare. So say pipatishuhu iti subantam, tatra pipatisha iti sannanta dhatuhu, धातौ तत्र द्वित्वादिकं भवति, तस्य कृदन्त रूपं भवितुम् अर्हति। सो बीभत्स इत्यत्रापि तथैव। सो देयर आल्सो इट इज अ प्रत्यय, धातोः प्रत्ययः अस्ति। जुगुप्सा, बीभत्स इत्यादिषु धातूना एव निष्पन्नानि नामपदानि, धातोः एव द्वित्वम् अभ्यासकार्याणि च भवन्ति।
अन्ये केऽपि प्रश्नाः सन्ति वा? Always all four are mandatory? No. If possible, whatever is possible, we can apply depending on the dhatu. If the dhatu doesn't have a dirgha, we don't need to apply hrasvaha. If it does not have a mahaprana, we don't need abhyase charcha. If it does not have a kavarga or hakara, we won't get kuhoshchuhu. That is why I showed in these two. In juhu, we have applied only kuhoshchuhu and abhyase charcha. Whereas in bibhi, it is only hrasvaha and abhyase charcha. Any combination is possible, including all four or none. Kadachit tu kimapi na bhavati. Kadachit, very rare, but it is possible that there is nothing. Yatha chi dhatuh asti chet, chi kevalam dvitvam bhavati. Tatra abhyasakaryameva na bhavati. Ekah eva hal asti, hrasvaha eva asti. Kimapi abhyasakaryam na bhavati. So it is all depending on the condition. If the condition exists, then we can apply any of them in any combination. Agre gacchamaha. एतदेव किञ्चित् अधिकं स्यात् किन्तु अग्रे बहु सरलमेव अतः अद्य इतोपि 10 निमेषेषु अन्येषां गणानां समापयामः कुत्रापि कोऽपि क्लेशः नास्ति अत्रैव अभ्यासं कुर्वन्ति चेत् अभ्यासकार्यं सुलभतया आगच्छति तत्र क्लिष्टता कापि नास्ति यस् प्रश्नः अस्ति वा चारुलता What I want to ask was the order in which we should go is as you explained. Yes, the same order. Haladesheshah, hrasvaha, kuhoshchuhu and abhyase charcha. Okay. Agre chaturthah ganaha divadi divadibhyah shyan vikaranah bhavati shyani shakarasya lashakvatadhite iti samya nakarasya halantyam iti तस्य लोपः य इति शिष्यते अत्र अस्य विशेषः अपित् प्रत्ययः शप् इति पित् प्रत्ययः श्यन् इति अपित् प्रत्ययः अपित् प्रत्ययः चेत् किं सर्वत्र सार्वधातुकेषु सार्वधातुकम् अपित् इति सूत्रमस्ति कः अर्थः अपित् सार्वधातुकं ङिद्वत् भवति सार्वधातुक प्रत्यय what is सार्वधातुक तिङ् षित् सार्वधातुकम् अयं षित् प्रत्ययः अतः सार्वधातुकः अपित् सार्वधातुकं ङिद्वत् भवति behaves like ङित् यद्यपि अत्र ङकारः इत्संज्ञकः नास्ति तथापि ङिद्वत् भवति अतिदेशः imposition of properties of one on the other. So सार्वधातुक प्रत्ययः अपित् अस्ति चेत् झटिति तत्र ङिद्वद् भावः ङिद्वद् भावस्य किं फलं किङिति च इत्यनेन गुणनिषेधः गुणवृद्धिनिषेधः गित् कित् ङित् निमित्ते इग्लक्षणे गुणवृद्धि नस्तः वृद्धिरादै चदेङ्गुणः इको गुणवृद्धि न इत्युक्ते गुणवृद्धि न कुत्र न धातुलोप अर्धधातुके ङिति च ङिति परे गुणः वा वृद्धिः वा न भवति that is the fundamental difference between shap and all other vikaranas shyan shnu shnam shna sarvepi apit pratyayah atah गुणः न भवति विकरणे परे गुणः न भवति गुणनिषेधः भवति सो यत्र यत्र अपित् प्रत्ययः तत्र गुणनिषेधः भवति अतएव दिव् धातुः दिव् य अयं लघुपद धातुः यदि वादिगणे धातुः अस्ति तर्हि मोद मुद becomes मोद शुभ becomes शोभ लघुपद गुणः भवति अत्र गुणः न भवति तत्र दीर्घः भवति दिव् य becomes दीव्य हलि च इति सूत्रं र्वोरुपधाया दीर्घ इकः हलि च र्वोः उपधायाः रेफवान्तस्य उपधायाः
सो र्वोः इति अनुवर्तते उपधायाः दीर्घः देयर इज एन उपधा दीर्घ कदा अन्ते रेफः वकारः वा अस्ति चेत् उपधायाः दीर्घः भवति हलिपरे सो रेफ वकारान्त धातोः उपधाभूतस्य इग्वर्णस्य हलिपरे दीर्घः सो दिव य इत्यस्ति हलि च इत्यनेन दीर्घे दीव्य इति अङ्गम् एवमेव सिव य अत्रापि वकारान्तः धातुः हलिपरे दीर्घे कृते सीव्य दीव्य सीव्य इति चतुर्थगणस्य अङ्गम् पञ्चमगणः पञ्चमगणे स्वादिभ्यः श्नुः श्नु विकरणः शकारस्य इत्संज्ञायां लोपे नु इति शिष्यते अयमपि अपित् प्रत्ययः गुणः न भवति सो सु नु सुनु like we had bhu it became bho गुणः अत्र गुणः न भवति किमर्थं श्नु प्रत्ययः अपित् अस्ति अपित्वात् निद्वद् भावः निति च इति गुणनिषेधः सो सुनु सुनु सिनु सिनु किमपि कार्यं नास्ति साक्षात् धातोः प्रत्ययस्य योजनम् षष्ठः तुदादिगणः तुदादिभ्यः शः इति श प्रत्ययः श इत्यत्रापि अ इत्येव शिष्यते अयम् अपित् प्रत्ययः अत्रापि गुणनिषेधः सो तुद् अ तुद नुद् अ नुद अत्रैव भेदः ज्ञायते वादिगणे मुद् धातुः अस्ति मुद् अ बिकम्स् मोद पुगन्तलघुपधस्य च मोदते शोभते शुभ अ शोभ गुणः भवति षष्ठगणे गुणः न भवति only such dhatus have been selectively put into the sixth gana where you have the a as the vikarana but there is no guna in the dhatu so tuda nuda kimapi karyam nasti सप्तमः रुधादिगणः रुधादिभ्यः श्नम् इति श्नम् विकरणः लशक्वतद्धिते हलन्त्यम् इत्यपि अस्ति योजयामि मकारस्य हलन्त्यम् इति लोपः न इति शिष्यते अत्र विशेषः अयमपि अपित् प्रत्ययः अतः गुणः न भवति किन्तु अत्र विशेषः अयं मित् अस्ति श्नम् इत्यत्र मकारः इत्सम्यकः मित्वात् मिदचोन्त्यात् परः यथा इदितो नुम् धातोः इत्यत्र अन्त्यादचः परः नुमागमः एवम् अत्रापि अन्त्यादचः परः a very rare case where the pratyaya comes within a dhatu not after a dhatu so rudh na kutra bhavati ru ityatra ukarad anantaram na iti bhavati runadh evam bhid na ikarad anantaram shnam bhavati bhinad so dhatoho antyad achah parah so yatra halantah dhatuh asti तत्र मध्ये श्नम् प्रत्ययः भवति रुनद् भिनद् क्लियर अष्टमः तनादिगणः तनादिक्रियेभ्य उहु इत्यनेन उ विकरण प्रत्ययः उ इति आर्धधातुक प्रत्ययः अन्ये सर्वे विकरण प्रत्ययाः गणविकरणाः सार्वधातुकाः शप् श्यन् श्नु श श्नम् श्ना सर्वत्र शकारः इत्सम्यकः षित्वात् तिङ्क्षित् सार्वधातुकम् इति सार्वधातुकसंज्ञा भवति केवलम् अत्र आर्धधातुकं शेषः इत्यनेन अयम् आर्धधातुकप्रत्ययः अत्र विशेषः अत्र न दृश्यते सो तन् उ तनु सन् उ सनु किमपि कार्यं नास्ति धातोः विकरणस्य च योजने विशिष्टं कार्यं नास्ति नवमः क्रियादिगणः क्रियादिभ्यः श्ना इत्यनेन
श्ना तत्रापि शकारस्य इत्संज्ञायां ना इति भवति. सो अपित् प्रत्ययः गुणनिषेधः सर्वत्र समानम्. सो क्रीना becomes क्रीना. अत्र अग्रे णत्वमपि भवति. अट्कुप् वाङ्नुं व्यवायेपि इत्यनेन रेफः अस्ति. अतः णत्वं भवति चेत् क्रीणा इति भवति. किन्तु त्रिपाद्याम् अस्ति. पश्यामः त्रिपादिकार्याणि अन्ते क्रियन्ते. So you can do it. क्रीणा, प्रीणा, प्रीणा. णत्वं क्रियते चेत् प्रीणा इति भवति. अन्तिमः गणः चुरादिगणः. चुरादिगणस्य विशेषः एकं सूत्रमस्ति. सत्यापपाश सेना लोमत्वच वर्म वर्ण चूर्ण चुरादिभ्यो णिच्. तत्र मध्ये बहूनि प्रातिपदिकानि सन्ति. तत् त्यक्त्वा अन्ते चुरादिभ्यः णिच्. चुरादिगणे ये धातवः तेभ्यः स्वार्थे णिच् प्रत्ययः. तत्र अन्यः कोऽपि अर्थः नास्ति प्रत्ययस्य. स्वार्थे णिच्. सामान्यतः वयं निजन्तं पश्यामः प्रेरणार्थे णिच् भवति. पठति पाठयति गच्छति गमयति. सः भिन्नः. दशमगणस्य धातुभ्यः स्वार्थे णिच् भवति. सो चुरादिगणस्य धातुभ्यः णिच् इत्यत्र णकारस्य चुटु इति संज्ञा, चकारस्य हलन्त्यम् इति संज्ञा, तस्य लोपः. सो इ इत्येव शिष्यते. चुर् इ. णिच् इति आर्धधातुकप्रत्ययः. तिङ्क्षिद् भिन्नः. अतः पुगन्तलघूपधस्य च. बहुवारम् उक्तम्. गुणः सूत्रद्वयेन भवति. सार्वधातुकार्धधातुकयोः पुगन्त लघूपध. उपधायां लघु उकारः अस्ति. तस्य गुणः ओकारः. सो चोरि. चुर् इ becomes चोरि. चित् इ. चिति स्मृत्याम् इति धातुः. तत्र नुमागमः भवति. गतवर्गे पठितवन्तः. चिन्त् इ कर्तरि शप्. इदानीं चुरि चोरी चिन्ति णिच् प्रत्ययं योजयामः चेत् चोरी चिन्ति इत्यस्ति. इदानीं शप् अपि करणीयं. यतोहि सामान्यः कर्तरि शप् इत्यनेन छप् भवति. सो शपि अकारः. सो now what you have now, चोरी इति निजन्त धातुः, अ इति शप्. इदानीम् अत्र इगन्तम् अस्ति. अतः अत्र पुनः गुणः भवति. सार्वधातुक अर्धधातुकयोः इत्यनेन इकारस्य एकारः. चोरे अ. एचोऽयवायावः इत्यनेन अयादेशे एकारस्य अय चोरय. This is the reason we hear aya in all dashamagana dhatus. It is actually the णिच् plus a. E plus a. There is guna, it becomes a plus a, and then echoyavayavaha aya. Dhatu plus aya. Aya is because of the combination of णिच् and shap. So chinti a, gune krite chinte a, ayadeshe chintaya, choraya chintaya. Evam दशसु गणेषु विकरणस्य योजनेन किं भवति इति ज्ञातवन्तः. अत्र अस्ति भव एध अद् हन् जुहु बिभि दीव्य सीव्य. दीर्घः अस्ति हलिच इति. तृतीयगणे अभ्यासकार्यं. द्वितीयगणे किमपि नास्ति. भव इत्यत्र गुण अवादेशः. एध इत्यत्र किमपि नास्ति. सुनु सिनु तुद नुद किमपि नास्ति. रुनद् भिनद्. अन्त्यादचः परः श्नम् इत्येव. तनु सिनु किमपि नास्ति. क्रीणा प्रीणा णत्वं कृतं विकरणस्य. चोरय चिन्तय णिच् शप् मिलित्वा अय इति. इदमेव अङ्गम्. So with this we are going to move ahead into the next step. Right? अत्र अन्यः एकः अंशः ज्ञातव्यः. 1, 4,
6, 10 भव एध दिव्य सीव्य इत्यादिषु अदन्तम् अङ्गम् धातोः विकरणस्य च योजनेन अङ्गं ह्रस्व अकारान्तं भवति। शप् श्यन् श शप् सर्वत्र ह्रस्व अकारः अस्ति, अतः अङ्गम् अदन्तम् अस्ति। अन्यत्र द्वितीय पंचम सप्तम अष्टम नवम गणेषु अनदन्तम् अङ्गम् अदन्तं नास्ति। किं वा भवतु अन्ते तत्र व्यञ्जनं वा भवतु उकारः वा भवतु क्लेशः नास्ति। अनदन्तं न अदन्तम् इत्येव। तृतीयगणे तु अभ्यस्तम् उभे अभ्यस्तम् द्वित्वे कृते अस्य अभ्यस्तसंज्ञा अस्ति, अतः अदन्तमङ्गम् अनदन्तमङ्गम् अभ्यस्तमङ्गम्। This distinction is important moving ahead. अध्ययनगृहकार्यम् अस्ति। अत्र धातुपाठः अस्ति अष्टाध्यायी जालपृष्ठे। धातुम् अन्विष्यन्तु। मूलधातुः मूलधातुः तस्य अर्थः, तत्र इत्संज्ञा प्राकृतिककार्याणि, अनन्तरं गणविकरणस्य योजनम्। एतत् कृत्वा सर्वं कृत्वा किम् अङ्गं भवति? केषां धातूनाम्? अत्र उक्तानां धातूनां, not the 21 which we have already done. That is already there in the class. The purpose of this class, even though they say study 20 dhatus, why do they say that? Because if you study 20 dhatus, you will be able to extend this to at least 1800 dhatus. There are very few irregular dhatus. Vishesha dhatavah tatra adhikam ज्ञातव्यं भवति, किन्तु इदानीं सामान्यरीत्या वयं येषां विंशतेः धातूनाम् अध्ययनं कुर्मः तत्साहाय्येन at least 80%, 85% of the dhatu patha we will be able to deal with. अतः केवलम् अस्यैव अध्ययनं करोमि इत्यनेन प्रयोजनं नास्ति, परीक्षार्थमपि प्रयोजनं नास्ति। यतोहि परीक्षायां तु बहु सुलभप्रश्नान् एव पृच्छन्ति, एतावद् अध्येतव्यं नास्ति। किन्तु एवमेव अन्येषां धातूनामपि वयम् अप्लै कर्तुं जानीमः चेत् बहु उपयोगाय भवति। अतः अत्र अन्ये 10 धातवः सन्ति। So just go to the dhatu patha and type this. You will get the moola dhatu. Start from there, add the anga and see what is the anga you get. एतत् कुर्वन्ति चेत् अद्य यद्यदधीतं तस्य सर्वस्यापि अभ्यासः भवति। यदि एतत् कर्तुं नेच्छन्ति तर्हि एतेषामेव 20 धातूनां कुर्वन्तु। You can also practice on the 20 dhatus, but this will make you think because the answer is not ready-made available in the presentation. क्षम्यतां, किञ्चित् अधिकं जातं, किन्तु अस्मिन् प्रक्रमे एवमेव भवति because there is a specific target to end. I have specific targets for each class. किञ्चित् 10-15 निमेषाणाम् आधिक्यं भवेत्, क्षम्यताम्। यदि समयस्य एतदस्ति, you can leave and then catch up with recordings. Only na is numagama. Will na in 9th gana not come under that? No. Na is not numagama. See, numagama is only idito num dhatoh. Num ityasya agamaha numagamaha. Shnam iti saptamagane saha numagamaha na. Saha mit pratyayah. Wherever something is mit, it is added after the last ach. Tavadeva. Saha numagamaha na. In the shnam is not numagama. I just give a numagama as a illustration. Yatha numagamaha antyadatah parah bhavati. Evam shnam pratyayah. Atra shnam iti pratyayah antyadatah parah. Ru ityatra ukarat paraha na iti bhavati. तावदेव। श्ना प्रत्ययः मित् न, अतः सः अन्ते एव भवति, अन्त्याद् अचः परः न भवति। अन्ये केऽपि प्रश्नाः?
येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। धन्यवादाः। Wednesday 8 o'clock.